राजा दशरथ लिखित शनिस्तोत्राच्या दररोजच्या पठणाने शनीच्या प्रकोपापासून, कुंडलीतील शनिदोष, साडेसाती किंवा ढय्या यापासून मुक्ती मिळते। तसेच जीवनातील आर्थिक, मानसिक, शारीरिक अडचणी दूर होतात आणि शनिदेवाची विशेष कृपा प्राप्त होते। शनिवारी हे स्तोत्र वाचल्यास, ऐकल्यास सुखसमृद्धी, आपल्यामध्ये धैर्य, कठीण काळात कणखरपणे उभे राहण्यास, त्याचप्रमाणे परिस्थितीवर मात करण्यासाठी मनोबल वाढत राहते। दशरथ लिखित शनैश्चर स्तोत्रम। अस्य श्री शनैश्चर स्तोत्रस्य दशरथ ऋषिः शनैश्चरो देवता कोणोऽन्तको रौद्रयमो यबभ्रुः कृष्णः शनिपिङ्गलमन्दसौरिः नित्यं स्मृतो यो हरते च पीडां तस्मै नमः श्री रविनन्दनाय। सुरासुरा किं पुरुषो रगेन्द्रा गन्धर्व विद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। नरा नरेन्द्रा पशवो मृगेन्द्रा वनाश्च ये कीटपतङ्गभृङ्गाः पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशा पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्री रविनन्दनाय। तिलैरयवैरमाशगुडान्नदानै लोहिन नीलाम्बरदानतो वा प्रीणाति मन्त्रैर्निजवासरे च तस्मै नमः श्री रविनन्दनाय। प्रयागकूले यमुना तटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्री रविनन्दनाय। अन्यप्रदेशास्त्वगृहं प्रविष्टस्तदिवारे स नरः सुखी स्यात् गृहात् गतो यो न पुनः प्रयाति तस्मै नमः श्री रविनन्दनाय। स्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरीशो हरते पिनाकी एकस्त्रिधा ऋक्यजुः साममूर्ति तस्मै नमः श्री रविनन्दनाय। शन्यष्टकं य प्रयतः प्रभाते नित्यं सुपुत्रे पशुबान्धवैश्च पठेत्तु सौख्यं भुवि भोगयुक्तः प्राप्नोति निर्वाणपदं तदन्ते। कोणस्थपिङ्गलो बभ्रुः कृष्णो रौद्रोऽन्तको यमः सौरीशनैश्वरो मन्दः पिप्पलादेन संस्तुतः। एतानि दशनामानि प्रातरुत्थाय यः पठेत् शनैश्चरकृता पीडा न कदाचित् भविष्यति। इति ब्रह्माण्डपुराणे श्री शनैश्चर स्तोत्रं सम्पूर्णम्।